पयतुश्रेष्ठतमाय कर्मणाप्याय त्वमग्न्या देव भागमूर्त्यस्वते पयस्वते प्रजापतेरनमीवायक्ष्मावस्तेन ईशतमाघशगुंसो रुद्रस्य हेतिः परिवो व्रणक्तध्रुवा अस्मिन् गोपतो स्यात बह्वीर् यजमानस्य पशून् पाहि ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वत वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽज्यायागश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽर्ध्व उदयेत्पुरुषः पादोऽस्येहाभवात्पुनः ततो विश्वन्यक्रामत् साशनानशने अभि